वदध्वम् संवो मनांसि जानताम् इत्येतं मन्त्रं व्यवहरन्तः प्रियाः श्रोतारः नमस्कारः। संस्कृत साप्ताहिकी कार्यक्रमे भवतां हार्दिकम् अभिनन्दनम्। अहमस्मि लता, कार्यक्रमस्य उद्घोषिका। आयान्तु सर्वादौ सुभाषितं शृण्वन्तु। प्रस्तोत्री अस्ति केरले कोट्टयम् स्थितस्य केन्द्रीय विद्यालयस्य अष्टमी कक्षायाः छात्रा हिमगंगा। त्वरा सर्वकार्येषु त्वरा कार्य विनाशिनी त्वरमाणेन मूर्खेण मयूरो वायसी कृतः। अर्थ: अपने सभी कार्यों को जल्दबाजी में नहीं करना चाहिए, क्योंकि जल्दबाजी किया जा रहे कार्य का विनाश कर देती है। एक मूर्ख के द्वारा जल्दबाजी में किया हुआ कार्य का परिणाम ऐसा ही होता है जैसे कि वह बनाने चला था एक मोर की मूर्ति पर बन गई एक कौवे की मूर्ति। इदानीम् अग्रिमं प्रभागं प्रति सरामः। प्रसंगाख्ये अस्मिन् भागे दशावतार स्तोत्रं प्रस्तौति नरेन्द्र दत्त सेमवालः। प्रलय पयोधि जले धृतवानसि वेदम् विहित बहित्र चरित्र मखेदम् केशव धृत मीन शरीर जय जगदीश हरे हरे हरि जय जगदीश हरे। क्षितिरति विपुलतरे तव तिष्ठति पृष्ठे धरणि धरण किण चक्र गरिष्ठे केशव धृत तच्छ परूप जय जगदीश हरे हरे हरि जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे। साधु शान्तमानसाः श्रोतारः जागतिकान् घटनाक्रमान् श्रोतुं चलामः साप्ताहिकी वार्ता भागं प्रति। साप्ताहिकी हि वार्ताः संकलय्य प्रस्तौति पुरुषोत्तम शर्मा। प्रधानमन्त्री नरेन्द्र मोदी संघाई सहयोग संघटनस्य राष्ट्रप्रमुखाणां परिषदोपवेशनं समबोधयत्। इदम् उपवेशनं गतदिने ताजिकिस्तानेन अन्तर्जाल माध्यमेन आयोजितम्। वित्तमन्त्री निर्मला सीतारामनः शुक्रवासरे लखनऊनगरे वस्तुसेवाकर परिषदः पञ्चचत्वारिंशे उपवेशने अध्यक्षतां कृतवती। कोविड महामार्याः पश्चात् प्रथमोपवेशनमिदम् अस्ति यत् दृश्यश्रव्याङ्कनरहितं वर्तते। गुरुवासरे गुजरातस्य नूतन मुख्यमन्त्री भूपेन्द्र पटेलः पदगोपनीयतायाः शपथवचनं स्वीकृतवान्। नूतन मन्त्रिमण्डले चतुर्विंशतिः मन्त्रिणः सम्मिलिताः सन्ति। उपराष्ट्रपतिः अथ राज्यसभायाः सभापतिः एम् वेंकैया नायडुः प्रधानमन्त्री नरेन्द्र मोदी लोकसभायाः अध्यक्षः ओम बिरलाः संसद टीवीति वाहिन्याः शुभारम्भं कृतवन्तः। लोकतन्त्रस्य अन्ताराष्ट्रिये दिवसे प्रारब्धस्य संसद टीवीत्याख्यस्य कार्यक्रमस्य मुख्यरूपेण चतस्रः श्रेण्यः भविष्यन्ति। अस्य मासस्य पञ्चदशे दिनांके एकाशीतितमम् अखिल भारतीय पीठासीनानाम् अधिकारिणां सम्मेलनम् आयोजितम्। अस्मिन् सम्मेलने देशस्य विधानसभायाः अध्यक्षाः सम्मिलिताः। श्रोतारः साम्प्रतं संस्कृत समाराधकेन समं साधितः साक्षात्कारः प्रस्तोष्यते। तदर्थम् अस्माकं पुरतः विराजते सम्माननीयः प्रोफेसर उमेश शर्मा महोदयः। भवता समं संवादं साधयति डॉक्टर साधना शर्मा। संस्कृत साप्ताहिकी कार्यक्रमस्य अस्मिन् अंके संवादाय समुपस्थिताः सन्ति अस्माकं समक्षे छात्र वत्सलाः, कुशलाः प्रशासकाः, कुलपतिचराः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य स्नातकोत्तर व्याकरण विभागाध्यक्षः, स्नातकोत्तर प्रभारिणश्च प्रोफेसर उमेश शर्मा महोदयः। महोदय, अहम् साधना शर्मा,
आकाशवाण्याः पक्षतः संस्कृत साप्ताहिकी कार्यक्रमस्य अस्मिन् अंके भवतां स्वागतं करोमि। भवत्याः श्रोतॄणां च अहं हार्दिकं स्वागतं व्याहरामि। महोदय, भवद्भिः स्नातकोत्तर व्याकरण विभागे संस्कृत वाङ्मये व्याकरणस्य महत्ता इत्यस्मिन् विषये अन्ताराष्ट्रिय संगोष्ठी समनुष्ठिता आसीत्। विषयम् इमं प्रतिपादयन्तु कृपया। संस्कृत वाङ्मये व्याकरणस्य मुखस्थान यथा वर्तत इति सर्वे संस्कृतानुरागिणः इदानीं कुर्वन्ति। प्रथमे हि व्याकरणे विद्वांसः इति मीमांसकाः अपि सहृदयेन कथयन्ति। षट्सु वेदाङ्गेषु व्याकरणस्य प्राधान्यं सार्वजनीनमस्ति इति सर्वे जानन्ति। व्याकरणस्य प्राधान्यं मनसि निधाय स्नातकोत्तरव्याकरणविभागेन जनवरी मासे एकान्ताराष्ट्रिया संगोष्ठी समायोजिता जाता। तस्याः संगोष्ठ्याः विषयः संस्कृतवाङ्मये व्याकरणस्य महत्ता इति आसीत्। अस्याः गोष्ठ्यां बहवः प्रतिभागिनः भागं गृहीतवन्तः। अस्याः गोष्ठ्याः मुख्यातिथ्यत्वेन उपस्थिताः श्रीमानदेशपाण्डेयः अनेकादेशात् आसन्। महोदय, भवन्तः तु अन्ताराष्ट्रिय संगोष्ठ्याम् अथवा राष्ट्रिय संगोष्ठ्याम् तत्पराः सन्ति। इतोपि भवद्भिः सितम्बर मासे समास शक्ति विमर्शः अस्मिन् विषयेपि अन्ताराष्ट्रिय संगोष्ठी कृता। मम विभागस्य अयं प्रयासः विद्यते यत् मासं मासम् एका राष्ट्रिया तथा च अन्या अन्ताराष्ट्रिया गोष्ठी भवेत्। भवन्तः जानन्तु यत् सितम्बर मासस्य त्रितारिकायां समासशक्ति विषयम् इति आधारीकृत्य एका अन्ताराष्ट्रिया गोष्ठी समायोजिता। अस्यां गोष्ठ्यां द्विशताधिकाः प्रतिभागिनः अन्तर्जालमाध्यमेन संलग्नाः आसन्। मुख्यातिथित्वेन उत्तरकोरियानेता श्रीरशङ्करः नामकाः विद्वांसः सारगर्भितं वक्तव्यं प्रस्तुतवन्तः। बनारस हिन्दू विश्वविद्यालयात् श्री रमाकांत पांडेय महाभागा अपि वैदुष्पन्नं भाषणं अकुर्वन्। गोष्ठ्याः अध्यक्षाः कुलपतिवर्याः कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य प्रोफेसर शशिनाथ झा महाभागा आसन्। एवं प्रकारेण अस्याः गोष्ठ्याः पूर्ण सफलता संजाता। महोदय, भवद्भिः एकं पुस्तकं विरचितं ब्रिलियंट संस्कृत सुबोधिनी इति नामकम्। संस्कृतं कठिनं वर्तते, संस्कृत भाषा सुबोधिनी कथम् अस्ति? भवन्तः सर्वे श्रोतारः विदां कुर्वन्ति यत् ब्रिलियंट संस्कृत सुबोधिनी नामकं यत् पुस्तकं मया सरल सहज स्वभावेन विरचितं संस्कृतस्य बालानां सुबोधाय प्रायः सर्वाणि प्रकरणानि हिन्दी संस्कृतयोः माध्यमयोः पुस्तकमिदं मया विरचितम्। छात्राणां कृते पुस्तकमिदम् उपयोगित्वं सिद्धयति। वर्तमानसमये व्याकरणस्य काठिन्येन छात्राः सुगमतया व्याकरणस्य सारल्यं पक्षम् अवगच्छेयुः। इमामेव भावनाम् आधारीकृत्य पुस्तकम् इदं मया विरचितम्। प्रकृतपुस्तकस्य नाम एव वर्तते सुबोधिनी। पुस्तकम् इदं संस्कृतं सरलतया बोधयितुं सामर्थ्यम् अधिगच्छति। यथा नाम तथा गुणः अस्य पुस्तकस्य वर्तते। आचार्यः, भवन्तः एकादशोत्तर द्विसहस्रतम ख्रीष्टाब्दस्य मार्च मासस्य षोडश दिनाङ्कात् अगस्त मासस्य एकदिनाङ्कं यावत् कुलपति पदे आसन् कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य। तत्र एतत् श्रूयते यत् स्वकाले भवद्भिः समयानुबन्धनं पालितं, पुनः उत्कोचस्य प्रतिषेधार्थमपि अभियानं प्रचालितमासीत्। भवन्तः जानन्ति यत् यथा व्याकरणशास्त्रे शब्दानुशासनं महद्वाक्यस्य प्राधान्यम् अस्ति, तथैव यदा कुलपतिपदे अहं समासीनः आसम् तदा सर्वेषां शिक्षकाणां कर्मचारिणां च कृते समयानुशासनं पालनीयम् इति मदीया प्रतिबद्धता आसीत्। विश्वविद्यालयस्य सर्वे पदाधिकारिणः शिक्षकाः कर्मचारिणश्च
लोभस्य सर्वतोभावेन संपर्णं कुर्वन्तु इति मदीया शास्त्रीया घोषणा आसीत्। मम काले एते सर्वे कर्मचारिणः मदीयां घोषणां सरलतया सहजतया च पालयन्ति अस्म इति मत् कृते सौभाग्यस्य विषयः आसीत्। महोदय, एतत् दृश्यते यत् भवन्तः काले काले सदैव सूक्तिः वदन्ति स्मरन्ति च। भवन्तः सूक्तिभिः कथं प्रेरिताः सन्ति? का च सूक्तिः भवतां प्रेरिका अस्ति? संस्कृतवाङ्मये अनेकाः सूक्तयः सन्ति। ताः सर्वाः सूक्तयः समस्तमानवानां कृते प्राणिनां च कृते पथप्रदर्शिकाः सन्ति इति अहम् अनुमेयोमि। यथा अयं बीजः करोमीति गणना लघुचेतसा उदारचरितानां तु वसुधैव कुटुम्बकम्। संस्कृतवाङ्मये जातिषः औदार्यभावः परिलक्ष्यते, तादृशः औदार्यभावः अन्यासां भाषायां वा अन्येषु वाङ्मयेषु नानुभूयते। एका अन्या च सूक्ति वर्तते, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभागे। एतादृशी भावना संस्कृतवाङ्मया इतरेषु वाङ्मयेषु नोपलभ्यत इति मदीयः दृढः विश्वासः वर्तते। कोऽपि मानवः यदि संस्कृतवाङ्मयस्य एकामपि सूक्तिं यदि अभिलक्ष्य स्वकीयजीवनस्य अनुसरणं यदि कुर्यात् तर्हि तस्य मानवस्य जीवनं सफलतां प्राप्स्यति इति मदीयः दृढः विश्वासः वर्तते। आचार्य, अद्य संस्कृतसाप्ताहिकी कार्यक्रमे भवद्भिः सहजतया सरलतया पथः प्रदर्शितम्। अस्य संवादस्य कृते समयः परिकल्पितः, अतः धन्यवादः। नमो नमः। भवतां सर्वेषां श्रोतॄणां कृते पौनःपुन्येन हार्दिकधन्यवादान्। आचार्यवरस्य संस्कृतं प्रति प्रकटितान् विचारान् श्रुत्वा उपकृताः वयं चलामः अग्रे बालमनो वल्लरी भागे। अत्र प्रभागे दिल्ल्याः द्वारकास्थितस्य बालभारती पब्लिक विद्यालयस्य अष्टमी कक्षायाः छात्रः शिवांश भार्गवः प्रस्तौति एकां ज्ञानप्रदां कथाम्। नमो नमः। अहं बाल भारती पब्लिक विद्यालयस्य सप्तमी कक्षायाः छात्रः शिवांशः। एकां कथां श्रावयामि। अस्य शीर्षकम् अस्ति बकस्य प्रतिकारः। एकस्मिन् वने शृगालः बकः च निवसतः स्म। तयोः मित्रता आसीत्। एकदा प्रातः शृगालः बकम् अवदत्, मित्र, श्वः त्वं मया सह भोजनं कुरु। शृगालस्य निमन्त्रेण बकः प्रसन्नः अभवत्। अग्रिमे दिने सः भोजनाय शृगालस्य निवासम् अगच्छत्। कुटिल स्वभावः शृगालः स्थाल्यां बकाय क्षीरोदनम् अयच्छत्। बकम् अवदत् च, मित्र, अस्मिन् पात्रे आवाम् अधुना सहैव खादावः। भोजनकाले बकस्य चुञ्चः स्थालितः भोजन ग्रहणे समर्था न अभवत्, अतः बकः केवलं क्षीरोदनम् अपश्यत्। शृगालः तु सर्वं क्षीरोदनम् अभक्षयत्। शृगालेन वञ्चितः बकः अचिन्तयत्। यथा अनेन मया सह व्यवहारः कृतः, तथा अहम् अपि तेन सह व्यवहरिष्यामि। एवं चिन्तयित्वा सः शृगालम् अवदत्, मित्र, त्वम् अपि श्वः सायं मया सह भोजनं करिष्यसि। बकस्य निमन्त्रेण शृगालः प्रसन्नः अभवत्। यदा शृगालः सायं बकस्य निवासं भोजनाय अगच्छत्, तदा बकः सङ्गीन मुखे कलशे क्षीरोदनम् अयच्छत्। शृगालं च अवदत्, मित्र, आवाम् अस्मिन् पात्रे सहैव भोजनं कुर्वः। बकः कलशात् चुञ्च्वा क्षीरोदनम् अखादत्।
परन्तु शृगालस्य मुखं कलशे न प्रविशत् अतः बकः सर्वं क्षीरोदनम् अखादत् शृगालः च केवलम् ईर्ष्या अपश्यत् शृगालः बकं प्रति यादृशं व्यवहारम् अकरोत् बकः अपि शृगालं प्रति तादृशं व्यवहारं कृत्वा प्रतिकारम् अकरोत्। संस्कृतानुरागिणः श्रोतारः, अधिविश्वं संस्कृत समाराधकाः किं नवम् आचरन्तीति ज्ञातुं संस्कृत दिग्दर्शन भागं प्रस्तौमः। प्रस्तोत्री अस्ति सुषमा कुमारी। पुणे स्थितेन डेक्कन कॉलेज स्नातकोत्तर संशोधन संस्थायाः संस्कृत कोश शास्त्र विभागेन राष्ट्रिय संस्कृत दिनम् अभिलक्ष्य समारोह विशेषः समायोजितः। सेप्टेम्बर मासस्य 17 दिनांके सम्पन्नेऽस्मिन् कार्यक्रमे संस्थायाः कुलपतिः डॉ अरविन्द जामखेडकर महोदयः अध्यक्षतां कृतवान्। ख्यात कीर्तिः श्रीमती मंगला कवठेकरः सहभागिभिः सह वार्तालापं कृतवती। संस्कृत भारत्याः अमेरिका कनाडा शाखया प्रतिदिनं संस्कृतम् इत्येतत् प्रकल्पस्य अंगत्वेन अस्य मासस्य 12 दिनांके भाषण कार्यक्रमः आयोजितः। कार्यक्रमस्य विषयः आसीत् रामायणस्य सौन्दर्यं सुन्दरे इति। वक्ता चासीत् श्रृंगगिरि केन्द्रीय संस्कृत विश्वविद्यालयस्य आचार्यः श्री सूर्य नारायण भट्टः। उत्तराखण्ड संस्कृत अकादमी अगस्त मासस्य 20 दिनांकात् सितम्बर 20 यावत् संस्कृत मास महोत्सवस्य आयोजनं करोति। अत्रैव क्रमे सितम्बर मासस्य 15 तिथौ हरिद्वार जनपदे संस्कृत संगोष्ठी समायोजिता। विषयः आसीत् विविध पादपानां धार्मिकं वैज्ञानिकं च महत्वम्। मान्याः, भारतस्य एकता एव भारतस्य श्रेष्ठता इति तु सर्वे एव जानन्ति। विविध भाषा संवलिते देशेपि एकता अस्ति। तावत् एकत्व प्रकाशके अग्रिमे प्रभागे मुदिता वेतालः शिक्षयति भाषात्रये 5 वाक्यानि। प्रथमं वाक्यमस्ति, भारतस्य तिस्रिषु दिशासु समुद्र तटाः सन्ति। पहला वाक्य है, भारत के तीनों दिशाओं में समुद्र तट है। मारवाड़ी में भारत रे तीनों दिशाओं में समुद्र तीर है। द्वितीयं वाक्यमस्ति, अस्मादेव कारणात् भारत देशः प्राय द्वीपः इति कथ्यते। दूसरा वाक्य है, इसी कारण भारत को प्राय द्वीप कहा जाता है। मारवाड़ी में इन कारण भारत ने प्राय द्वीप कहवे। तृतीयं वाक्यमस्ति, पूर्व दिशायां बंगोपसागरः, दक्षिण दिशायां हिंद महासागरः, पश्चिम दिशायां च अरब सागरः अस्ति। तीसरा वाक्य है, पूर्व दिशा में बंगाल की खाड़ी, दक्षिण में हिंद महासागर और पश्चिम में अरब सागर है। मारवाड़ी में पूर्व दिशा मोए बंगाल की खाड़ी, दक्षिण मोए हिंद महासागर और पश्चिम मोए अरब सागर है। चतुर्थम वाक्यमस्ति, एतेषां त्रयाणाम् अपि सागराणाम् संगमः कन्याकुमारी तटे भवति। चौथा वाक्य है, तीनों सागरों का संगम कन्याकुमारी तट पर होता है। मारवाड़ी में कन्याकुमारी तीर माते तीनों सागर रो संगम है वे। पंचमं वाक्यमस्ति, कन्याकुमारी तटे पूर्णिमायां चंद्रोदयः सूर्यास्तं च युगपदेव द्रष्टुं शक्यते। पांचवा वाक्य है, कन्याकुमारी तट पर पूर्णिमा के दिन सूर्यास्त और चंद्रोदय एक साथ देखा जा सकता है। मारवाड़ी में इन तीर माते पूर्णिमा रे दिन सूर्यास्त और चंद्रोदय एक साथ ही देखो जावे। धन्यवाद। सम्मान्याः श्रोतृजनाः, साम्प्रतम् इतिहासे घटिताः घटनाः प्रस्तूयन्ते। सितम्बर मासस्य 14 दिनांकः हिन्दी दिवसत्वेन आयोज्यते। सितम्बर मासस्य 15 दिनांके अभियान्त्रिकी दिवसः मान्यते। अपि च सितम्बर मासस्य 15 एव दिनांके अन्ताराष्ट्रियः लोकतन्त्र दिवसः अपि परिपाल्यते। सुधियः श्रोतारः, कार्यक्रम विषये स्व प्रतिक्रियां प्रेषयितुं अस्मदीयं अन्तर्जालीयं संकेतम् अवधारयन्तु भवन्तः। अस्माकं ईमेल संकेतोऽस्ति sanskritsaptahiki@gmail.com। इदानीं तु अस्य अंकस्य समापनकालः समीपं समागतः। अग्रिमे अंके नवम् एकम् अंकम् आदाय पुनः उपस्थास्यामः। आज्ञापयन्तु तावत्। नमो नमः।